ఎవ్రీవన్, ఈరోజు వీడియోలో వచ్చేసి దశమహావిద్యలలో ఒక దేవత అయినటువంటి రాజశ్యామల అమ్మవారి దేవాలయానికి వెళ్ళబోతున్నాము. మనకు ఈ దేవాలయంలో అమ్మవారితో పాటు పరమశివుడు కూడా మనకు దర్శనమిస్తారు. అలాగే దుర్గామాత, గణపతి, సూర్య భగవానుడు, అలాగే సుబ్రహ్మణ్యేశ్వర స్వామితో పాటు ఈ దేవాలయం మనకు దర్శనం అనేది ఇస్తుందండి. ఈ దేవాలయము శ్రీ మాతంగి రాజశ్యామల సహిత శ్రీ నాగామృత లింగేశ్వర స్వామి పంచాయతన దేవాలయం అండి. ఫస్ట్ మనము ఈ టెంపుల్ ఎక్కడుందనే తెలుసుకుందాం. ఈ టెంపుల్ వచ్చేసి వరంగల్ డిస్టిక్ నర్సంపేటలో ఈ దేవాలయం మనకు దర్శనం అనేది ఇస్తుందండి. రాజశ్యామలాదేవి ఒక శక్తివంతమైన దేవత అండి. అలాగే 10 విద్యలలో ఒక విద్య అయినటువంటి రాజశ్యామలాదేవి అమ్మవారి గురించి బ్రహ్మాండ పురాణంలో ప్రస్తావించబడినదండి. రాజశ్యామల అమ్మవారిని పూజించడం వలన రాజవైభవం, ఉన్నత పదవులు అనేది లభిస్తాయి. వీటితో పాటు జ్ఞానసిద్ధి, వాక్సిద్ధి అనేది అందుతుందండి. అలాగే అమ్మవారిని పూజించడం వలన జనాకర్షణ, ధనాకర్షణ పొంది ఉన్నత స్థాయికి తీసుకెళ్తుందండి అమ్మవారు. ప్రస్తుతం కొంతమంది రాజకీయ నాయకులు రాజశ్యామల అమ్మవారిని పూజించి ఉన్నత పదవులు అనేది పొందారండి. అలాంటి అమ్మవారు మన నర్సంపేటలోనే కొలువుతీరారు. ఇంత మహిమగల అమ్మవారిని పూజించే భాగ్యం కల్పించిన బ్రహ్మశ్రీ వెన్నపల్లి నిశాంత్ శర్మ అవధాని పూజారి గారికి వందనాలండి. ఈ దేవాలయంలో నిత్యము అర్చనలు, అభిషేకాలు, మద్యపానం, హారతి, అమావాస్య రోజులలో ప్రత్యేక పూజలు, అలాగే కార్తీక మాసంలో, మాఘమాసంలో, ఆషాఢ మాసంలో, అలాగే శ్రావణ మాసాలలో ప్రత్యేక పూజలు కూడా నిర్వహిస్తారు. ప్రతి బుధవారం కుంకుమార్చన, అలాగే కుబేర కుంకుమార్చనతో ఇక్కడ పూజలు అనేది నిర్వహిస్తారు. వీటితో పాటు 16 రకాల హారతి కార్యక్రమం కూడా ఇక్కడ నిర్వహిస్తారండి. ఇప్పుడు మనము అమ్మవారి ఆలయంలో పంచామృత అష్టగంధాలతో అభిషేకం అనేది నిర్వహిస్తున్నారండి అయ్యగారు. ఈ అభిషేకంలో సినీ దర్శకులు, ప్రముఖ వ్యాపారస్తులు రాజశేఖర్ గారు వారి కుటుంబ సమేతంగా ఈ అభిషేకంలో పాల్గొన్నారండి. కన్నుల పండుగగా జరిగే ఈ అమ్మవారి అభిషేకాన్ని మనం కూడా తిలకిద్దాం పదండి. గణపతి పూజ ఫస్ట్ చేసిన తర్వాత అమ్మవారికి అభిషేకం అనేది నిర్వహించారండి అయ్యగారు. भिक्यानो मघवन्नाथमानां सखे मोधवशपते सखीनाम रणं कृधेरणकृत्सत्यशुष्मा भक्ते जदाभयराजे अस्मार श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजे भरवाजनीवती धीनामवित्रियवतु गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। गुरवेत् सर्वलोकानां विजयेत् भवरोगिणां विधयेत् सर्वविज्ञानां दक्षिणामूर्तये नमः। तदेव लग्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव दियाबलं देवबलं तदेव लक्ष्मीवदेन्द्रे तत्स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पात्रो धनुर्धराः तत्र श्रीविजयोद्भोजद्रवाणे धर्मधर्मः सुमृतेत् सकल कल्याणं भाजनं यत्र जायते पुरुषस्तवजन्नित्यव्रजामि शरणं हरिं सर्वथा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदयस्थोर्भगवानं मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवाः येषामिन्द्रियवदस्यामो हृदयस्थो जनार्थः आपदामपहर्तारं दातारं सर्वसम्पदाः लोकाभिरामं श्रीरामं भूयो नमाम्यहम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णिकाः लम्बोदरश्च विकटाविघ्नराजोगणाध्यप धूमकेतुर्गणाध्यक्षः पालचन्द्रो गजार्णनाः वक्रतुण्डः शूर्पकर्णो हिरण्यस्कन्दरोर्वज षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे प्रवेशे विद्यमे तथा संग्रामे सर्वकार्येषु विघ्नः स्वस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभेत्सदार्थसिद्ध्यर्थं पूजितो यत्सुरासुरैः सर्वविघ्नोपशान्तये तस्मै श्रीमहागणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। ओं श्री लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शशिपुरन्दराभ्यां नमः। अरुन्धती वसिष्ठाभ्यां नमः। श्री सीतारामाभ्यां नमः।
अनन्य ओम मातृदेवो भव मातृदेवो भव ओम पितृदेवो भव पितृदेवो भव ओम आचार्यदेवो भव आचार्यदेवो भव ओम अतिथिदेवो भव अतिथिदेवो भव इष्टदेवता इष्टदेवता नमः कुलदेवता नमः ग्रामदेवता नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः। श्री श्री राजश्यामला सहित श्री नागा अमृत लिंगेश्वर पंचायतन आलय मंडपे समस्त देवता ब्राह्मण हरिहर गुरु चरण सन्निधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन स्वस्य स्वे प्रभवादि क्रोधीनाम संवत्सरे सह कुटुम्बानां क्षेम स्थैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं इह जन्मनि जन्मान्तरेषु ज्ञानतो ज्ञानव सकल पाप नोदनार्थं मम कृत सकल मनोवाञ्छ सिद्ध्यर्थं इह जन्मनि भूभाग अनुग्रह सिद्ध्यर्थं स्थूल सूक्ष्म तनु त्रयाधिष्ठित कर्म कायिक वाचिक मानसिक लप्तोर्याम पापग्रह दोष निवारणार्थं निजकुल चारानुष्ठान परिहारेण सकल सूचित सामक्रता इहत्वा धूम त्रयाधिक संपूर्णता फल अवाप्त्यर्थं मंत्र यंत्र तंत्र विशशल्य मूलिकाचूर्ण दिग्बल प्रयोग व्यभिचार दोष निवारणार्थं स्त्रीदोष पुरुषदोष पितृदोष ब्रह्महत्या पाप दोष निवारणार्थं गुरुवृद्ध शिशुगो महिषी पाप स्त्रीदोष मार्जलादि शुनकताडन छेदन महा गृहाग्रत पापादि दोष निवारणार्थं ब्राह्मणादीनां सकल पाप मोदनार्थं स्त्री महादेवी श्यामलांबिका अनुग्रह साधा सिद्ध्यर्थं नीच चंडाल शाकिनी हाकिनी भूत प्रेत पिशाचादि निवारणार्थं राजश्यामला सहित श्रीनागामृत लिंगेश्वर अभिषेकं अहं करिष्ये। कंठर्धस्माश्रः मूलतत्त्वस्थार ब्रह्माध्यमा द्रुणाश्रः क्षदोत्सागरः सर्वे सप्तद्वीपासुन्दरः ऋग्वेदोऽथर्ववेदोऽथर्वणाः अङ्गेशसहिताः सर्वे कलशान्तसमाश्रिताः आकलशे शुद्धावती पवित्रे परसत्स्कृते मुक्तैर्विघ्नेषु वर्तते आपो वा इदगुं सर्वं विश्वा भूतानि आपः प्राणा वा आपः पशवः आपो नमापो मृतमापत्सम्राडापो विराडापस्वराडापश्चन्दागुस्यापो ज्योतिर्गुष्यापो यजोगुष्यापसत्यमापत्सर्वा देवता आपो भूर्भुवस्सुवरापवोम गङ्गे च यमुने च गोदावरी सरस्वती नर्मदे सिन्धु कावेरे जलेऽस्मिन् सन्निधिं कुरु
कावेरी तुंगा भद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याता पंचगंगा प्रकीर्तिताः आयान्तु श्री महादेवताभ्यायै नमो नमः पूजा द्रव्याणार्थे देवं संप्रोक्ष्य श्री महादेवताभ्यायै नमो नमः श्री श्यामलाम्बिकायै नमः प्रजापतिः प्रजया भूयासगम् तत्सवेर्यस्य पतयत्स्यामाः गोभ्यर्नात् देवाः प्रमणत्तु देवाः हत्वं देवताम्बिका देवी द्यमानोज्ज्वलाः स्त्रीधात्येवि महायुक्ताः परमेश्वरी परब्रह्मस्वरूपिणी महादेवी या देवी जयन्ते क्षमत्वां देवी प्रधादिकायै श्री श्यामलाम्बिकायै अथानन्दादिवदेवताभ्यायै नमो नमः सर्वाध्यक्षिण्याधिपतिगे शुद्धोदकस्नानः आपोविष्ठामयो भवस्तानभूज्यदधातना महिरणागचक्षसे यो शिवतमोरसः तस्य भाजयते हनः उषधेरिव मातरः तस्मा अरङ्गमामभोगस्य क्षयागतनवथा आपोदनयथा चनः शुद्धोदकान्त्वेन स्नानान्त्वेन अधिपतये नमो नमः नमो देव्ये महादेव्ये शिवाय सुपतं नमः नमस्ते भद्राय यथा साङ्गाय सपारिवाराय समाधिकायै सुरक्षितायै श्रीमातङ्गेश्वर्यै अधादिव्यं क्षवीपूर्वरूपं योत्तररूपं वाक्सन्धि विश्वासन्धानम् इत्यध्यात्मम् तेमासगुंहिता एवमेतामः सगुंहितायाः व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसे नान्नाद्येन सुवर्गेण लोके महादेवे सर्वपूज्यते वशङ्करी सर्वरक्षमहादेवी श्यामलाम्बिकायै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः ओमाप्यायस्य समेतते विश्वतत्सोमरश्मियं भवावाजस्य सङ्गधे क्षीरेण स्नापयामि दधिक्राविन्नोकादशं विष्णोरस्य वाजुनः सुरभिनो मुखागरदप्रणमायोगुं शितार्षतुराविन्नोकादशं विष्णोरस्य वाजुनः सुरभिनो मुखागरदप्रणमायोगुं शितार्षत दधना स्नापयामि स्वाधः परस्य दिव्याय जन्मनेः स्वाधरेन्द्राय स्वहवे तनाम्ने स्वाधरमित्राय वरुणाय भागवे बृहस्पतये मधुमागुम्धाभ्यः दधिक्रान्नोकादशं विष्णोरस्वस्य वाजुनः सुरभिनो मुखाकरतप्रणमायोगुं शितार्षतु दधुना स्नापयामि मधुवाता अर्दायते मधुक्षरन्ति सिन्धवः माधवीर्नः सन्तवोषधीः मध्वनक्तमुदोषसे मध्वमत्पार्थिवगुम्रजः मधव्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माद्वीर्गावो भवन्तु नः मधुना स्नापयामि स्वाधोत्तवस्य हृद्याय जन्मने स्वाधरेन्द्राय सुहवे तु नाम्ने स्वाधरमित्राय वरुणाय भागवे बृहस्पतये मधुमागुम्धाभ्यः राज्येन स्नापयामि आभिर्गेर्भिर्यदतो न पूनमाप्याय हरिवो वर्धमानः यथा स्वोत्रभ्यो महि गोत्राभिर्भोजिष्ठमानः अतथे स्यामा विप्रप्रावाभिषिण्यो माहासीद
तदेतदन्नाः या देवी सर्वदा क्षयन्ति यथो वा प्रजायन्ते प्रजाभ्यद्देवी पृथिवी महायन्ते यथा देवी फल्गुनी प्रजायन्ते आभिर्नो देवाः सविनयन्तु देवाः यथा तरेमा भूरद्यश्चामां प्रजया भूयासगुन्ना अवेर्यस्य पदयस्यामाः यथो विश्वाः प्रजायन्ते भूरग्नयेदः पृथिव्ये च ब्रह्मणे नमो तस्मग्नये नमः पृथिव्ये नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो ऋषिभ्यो मन्त्रपतिभ्यो मामांशयो मन्त्रकुता मन्त्रपतीं वाचमध्यया सकंसुसौषेण्याः मनुष्येभ्यस्तम्मा देवा अवन्तो शोभायै पितरो नुमदन्तु मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृता गजातमग्निं कविगुं सम्राजमतखञ्जनानामासन्नापात्रं जनयन्तु देवाः यदुश्चिष्ठाः प्रजायन्ते प्रजया भूयासगुं तत्सुवर्णकुं हिरण्यमभवतो तत्सुवर्णस्य हिरण्यस्य धामा आप्यायमानान् बहुधा जनेषु यदुश्चिष्ठाः प्रजया भूयासगुं नमो ब्रह्मणे नमो अस्वग्नये नमः पृथिव्ये नमः ओषधीभ्यः या चोदिता या चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमो ऋषिभ्यो मन्त्रपतिभ्यो मामां ऋषयो मन्त्रकुतो मन्त्रपतीं वाचमुद्धिया सकंसस्रौषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो नुमदन्तु यद्वागादुश्चरितं मम तदिन्द्रेण जयत तत्सह त्वं यतो वाचे शिशामति अस्मान् देव भगिनान् विद्वान् ययोध्यस्मज्जहरानमे नो भोजिष्ठान् ते नम भुक्तिं विधेम धातरायन्तः सर्वतत्स्वाहा प्रतिवेशोऽसि प्रमावाह्य प्रमावध्यस्व भोर्भवः सुवरिदिवा एतास्तिस्रोऽव्या हृदयः तासामहस्मै तान् च तथेम माहाजमस्मः प्रमेधयते मह इति तत् ब्रह्मा स आत्मा अंगान्यन्या देवता नमो ब्रह्मादिपतिभ्यः यथोऽध्यावा पृथिवी भूरग्नयेतः पृथिव्या भूयासगम्मा सवेर्यस्य पदयस्यामाः गोभर्णो देवात् समनक्तु यज्ञं गवां पतः फल्गुनेनां प्रजया भूयासगं स्वस्तिः प्रजयाभ्ययन्ति एतो वा प्रजायन्ते नमो ब्रह्मादिपतिभ्यः एते विश्वमिधन्येनाना पृथिवी भुवा क्षयन्ति गन्धद्वारान्दराधर्षां नित्यपुष्ठां गणेशनीम् ईश्वरेगुं सर्वभूतानां तवामिहो बह्वये श्रियं श्रीगन्धान् परिकल्पयामि भूरग्नये च पृथिव्ये च महते च स्वाहा ब्रह्मविदाप्नोति परं तथेषाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्मा यो वेदनिहितं गुहायान् परमेव्योमन्ना सोष्णुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः भूर्भुवः सुवरिति वा एतास्तिस्रोऽव्या हृदयः तासामहस्मै तान् च दद्धीम माहाचमस्वप्रवेधयते मह इति तद्ब्रह्मा स आत्मा अंगान्यन्या देवताः ब्रह्मतेन पुनीमहे भूत्या वा पृथिवी अन्या देवीः पृथिवीः प्रजायन्ते भवताः आदित्ये वयं निधात्यायन्ति प्रजया भूयासगुं तत्सुवर्णगुं हिरण्यमभवतु स्वस्तय आदित्यासो भवन्तः ब्राह्मणेष्वमृतगुं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन स
सहस्रधारेण पावमान्यः पुनन्तु माम प्राजापत्यं पवित्रं शताध्यामगुंहिरन्मयं तेन ब्रह्मविदो वयं यजामः इत्याह मृत्योर्मुक्षीयमामृतादिति भावै तदा भगस्य लीप्सन्ते त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मृक्षीयमामृतात् हरिणीं सुवर्णरदस्रजाम चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्तिनाथः प्रबोधिनीम् श्रियं देवी मुखह्वये श्रीर्मा देवी जुषताम कांसोऽस्मितां हिरण्यप्राकारामार्धराञ्जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां स्वामिभोगह्वये श्रियं चन्द्रां प्रभासां यजसा ज्वलन्तीं श्रियं लोके देवदुष्ठामुधाराम्। అమ్మవారి అభిషేకం కంప్లీట్ అయిపోయిన తర్వాత ఇక్కడ మనకు పరమశివుడు కూడా ఉన్నాడు కదండి. అంటే నాగామృత లింగేశ్వర స్వామి మనకి ఇక్కడ దర్శనమిస్తారు. స్వామివారికి కూడా అభిషేకం అనేది నిర్వహిస్తున్నారు. यामिशिङ्गिरिशन्तः हस्ते विभर्षस्तवे शिवाङ्गिरित्रताङ्कुरमाभिपुंसे पुरुषं जगतो शिवेन वदसा तवागिरिशात्स्यावधामसि यथा नत्सर्वमिज्जगत यक्ष्मगुं सुमना असत् अध्यवतदभक्ता प्रथमो दैव्योऽभ्यशको अहीगुश्च सर्वाण्यम्भयन् सर्वाश्रयादधान्यः असव्यस्ताम्रो अरुणवतभर्श्वमङ्गलः ये चेमागुं रुद्रानघतो यक्षशतान्तः स्तवसो वैशागुम्येण धीमहे असव्योपसर्पतमेलग्रेभो विलोहिताः उतैणं गोपादृशन्नदृशन्नदहार्यः उतैणं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षियागमीडिषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्वमुभयोरात्तनियोज्यामः याश्चते हस्तैषवः पराता भगवो पपा अवतत्यधनस्वं सहस्राक्षशते शुधे शीर्यशल्यानां मुखा शिवो नः सुमना भवाः विद्यन्दनः कपद्भ्यनो विशल्यो दानभागुं सुता अने सन्नस्येशव आभुरस्य निषङ्गतिः याते परमे दुष्टमहस्ते बभूवा ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मजा परिभुरा मनो हेतिरस्मामनमते अस्तुभगवन् विश्वेश्वराय महादेवागत्रयम्बकागत्र परान्तकागत्रकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो हरिकेशायोपवीतिने पृष्ठानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्तयाय वनानां पतये नमो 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 भवाय च रुद्राय च नमः सरुदाय च पशुपतये च नमः रुद्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थयाय च घोर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाभ्याय च नमः षष्ट्याय च धेन्याय च మనం సత్యాస్తం కదా అట్లా రాజు నమస్య గత్యాయ ప్రభాఖ్యాయ చ నమ ఇరణ్యాయ కిగుంశిలాయ చ క్షయనాయ చ నమః కవర్ధినే చ పులస్తగే చ నమో గోష్ఠ్యాయ చ
ऋह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसत्याय च रदस्याय च नमः शुष्याय च हृत्याय च नमो भृत्याय च लत्याय च नमः ऊर्ध्याय च सूर्ध्याय च नमः पर्ण्याय च वर्णसिद्ध्याय च नमो धनुर्मानाय च विघ्नते च नमः क्षतते प्रक्षतते च नमो वह्किरकेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो वत्सन्वत्केभ्यो नमः आमिर्हतेभ्यो नमः आमिर्वत्केभ्यः द्रावे उन्नतस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माधेर्माधूमो येषां किञ्चात् नाममतो यादेरद्रशिवातनो शिवा विश्वाः भेषजीः शिवा रुद्रस्य भेषजी त्वयानो मृडजीवसे इमागुं रुद्राय तपसे कपर्थिने क्षयद्वीराय प्रभरामहे मतिम्मा यथा नः समशद्विपदे चतुष्पदे विश्वं पृष्टं ग्रामे अस्मिन्ननात्रम्मा दृढानो रुद्रोतनोर्मयस्कुधि क्षयद्वीराय सुन्नमस्मेते अस्तु रक्षात्सनो यावतीर्वे देवताध्या वा पृथिवी घोरग्नये च पृथिव्ये च महते च स्वानरमताय जातमग्निं मा कवितुं सन्द्राजनतधञ्जनानामासन्नापात्रं जनयन्तु देवाः मूर्धा प्रजायन्ते त्रयम्बकं विरामे सुगन्धिं पुष्टिवर्धनं पुरोगारुकमिव बन्धनात् मृत्योर्मुक्षीय मामृताय रुद्र अग्निभ्य अप्रियवौषधीषय रुद्र विश्वाभवनाभिपेष तस्मै रुद्राय नमो अस्तु एते सहस्रमैदं पाशामित्योर्मत्याय हन्तवे तान् यज्ञस्य मागया सर्वान् नपयामहे मुच्यवे स्वाहा मुच्यवे स्वाहा प्राणानाङ्ग्रन्धरसरुद्रोमाभिषान्तकः तेनान्यनाप्याय स्वाहा नमो रुद्राय विष्णवे मुच्छर मे पाहि सदा शिवो కంప్లీట్ అయిపోయిన తర్వాత అమ్మవారికి ఒడి కూడా నింపుతున్నారండి.
చూసారు కదండి రాజశ్యామల అమ్మవారికి పంచామృత అష్టగంధాలతో అభిషేకం ఎలా చేశారనేది. అలాగే ఈ రోజున అమ్మవారికి ఒడి కూడా నింపారు. శ్రావణ మాసం కాబట్టి ఎంత అదృష్టం ఉంటే మన నర్సంపేటలోనే అమ్మవారు కొలువు తీరుతారండి. అమ్మవారిని మనమందరం కూడా దర్శించి అమ్మవారి కృపకు పాత్రులవుదాం. ఓం శ్రీమాత్రే నమః.